संक्षेपरामायणस्य व्याकरणंशानाम् अध्ययनम् इत्यस्मिन् वर्गे सर्वेषां स्वागतम्। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरुः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो। नमो नमः। We'll recite the shlokas first. Who wants to recite the shloka? So 5 shlokas is each. Venkateshwar Gopal Mahoday, please patatu. वाद्यमानः बहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावणतेन ते अनादृत्य तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचस्तस्याश्रमपदं तदा तेन माया विना दूरमपबाह्यानुपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषम् गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः शोकसंतप्तो विललापकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनम्। धन्यवाद महोदय। अन्यः कः अपि वदतु। सुशीला। Namaste, madam. I start from 56. तं निहत्य। तं निहत्य महाबाहुः ददाह स्वर्गतश्च सः स चापि कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवं सोऽभ्यगच्छन् महातेजाः शबरीं शत्रुसूदनः शबर्यां पूजितः सम्यक् रामो दशरथात्मजः पम्पातीरे हनुमता संगतो वानरेणः हनुमद्वचनाश्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद् रामो महाबलः आदितस्तद्यथा वृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतश्चैवाग्निसाक्षिकम्। अस्तु भगिनि, धन्यवादः। अन्यः कोऽपि वदति अधुना? You can mute yourself. Lali ji. Thank you, ma'am. Good morning. Sugriva. ततः वानरराज ततो वानरराजेन इत्यत्र। Okay. ततो वानरराजेन वैरानुकदनं प्रति रामायावेदिदं सर्वं प्रणयात् दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवश्च शङ्कितश्चासी नित्यं वीरेण राघवे
राघवप्रत्ययार्थं तु दुन्दुभेकायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम्। धन्यवादः। एतावत्पर्यन्तम् अस्माभिः दृष्टमस्ति। धन्यवादः महोदय। धन्यवादः। बहु उत्तमं, सर्वैः उक्तम्। अधुना तत्र अस्माभिः I think from 55th shloka we are not reciting the verbs. So let's we recite the verbs first and then we will proceed further. So now Sarita ji, will you recite the dah? Ekakshanam किञ्चित्। दहति हम्म। इति लिट्लकार दृश्यते। लिट्लकार एव ददाह इति एव। आम् आम् ददाह देहतुः देहुः। प्रथमम् एतत् सर्वं पठनीयं। दह भस्मीकरणे आम् आम् कर्तरि लिट्लकार। आम् दह भस्मीकरणे भुवादि परस्मैपदी सकर्मकः अनिट् कर्तरि लिट्लकारः परस्मैपदम्। ददाह देहतुः देहुः ददग्ध देहिथ देहतुः देह ददह ददाह देहिव देहिम। उत्तमम्। तत्पश्चात् प्रायः अभिगच्छ इति अस्ति। तर्हि गम् धातु अभि इति उपसर्गः। कः अपि अन्यः वदेत् अधुना। अभिगच्छ लोट्लकार। अस्तु, कः पठति? जानकी राजाराम जी पठतु। नमस्ते भगिनी। नमस्ते। अभिपूर्वक गम्लगतौ धातु भुवादि परस्मैपदी सकर्मकः अनिट् कर्तरि लोट्लकारः परस्मैपदम्। अभिगच्छतात् अभिगच्छताद् अभिगच्छतु अभिगच्छताम् अभिगच्छन्तु अभिगच्छतात् अभिगच्छताद् अभिगच्छ अभिगच्छतम् अभिगच्छथ अभिगच्छानि अभिगच्छाव अभिगच्छाम। अत्र अभिगच्छताम् इति अस्ति, न तु थाम् इति। अभिगच्छतम् अभिगच्छत, न तु थकारः। महाप्राणः नास्ति, अल्पप्राणः अस्ति इति स्मर्तव्यम्। उत्तमम्। अस्तु, धन्यवादः। अभ्यगच्छत् इति एव लङ् लकारे अस्ति। लङ् लकारः लङ्। अस्तु, अन्यः कः अपि वदेत् अधुना? श्यामला। नमस्ते महोदय। अभियोगे गम धातु गम्लु गतौ वादिगण परस्मैपदी सकर्मक धातु अनिट् कर्तरि कर्तरि लङ् लकारे अभ्यगच्छत् अभ्यगच्छद् अभ्यगच्छताम् अभ्यगच्छन् अभ्यगच्छः अभ्यगच्छतम् अभ्यगच्छत अभ्यगच्छम् अभ्यगच्छाव अभ्यगच्छाम। उत्तमं, बहु उत्तमम्। अग्रिम अशंसत् इति रूपः अस्ति। शंस शंसस्तुतौ। जितेंद्र जी। नमो नमः मैम। वदतु। I have to read lang lakar. आम्। So I have to read abhi and shans or only shans? Only shans.
Okay, okay. Ashamsat was the rupa used in the Okay, words. so shans. Hmm. Okay, shans धातु भवादिगण परस्मैपदी सकर्मक सेट धातु कर्तरी लंग लकार अशंसत अशंसद अशंसताम अशंसन अशंसः अशंसतम अशंसत अशंसम अशंसा अशंसा अशंसाव अशंसाम अशंस इति अस्ति न तु शंस इति नकारः नास्ति तत्र शं केवलम् इति उच्चारणीयं शंस इति उच्चारणीयम् ओके अशंसाव अशंसाम सर्वत्र शंस शंस, इत्यत्र ओके। अनुस्वारः अस्ति खलु अनुस्वारस्य उच्चारणं न तु म इति भवति न तु न इति भवति केवलम् ओके ओष्ठयोः हम्म। मेलनं कृत्वा इति उच्चारणीयम् शंस इति। अशंस अशंसत अशंसद अशंसताम अशंसन अशंसः अशंसतम अशंसतः अशंसत अशंसम अशंसाव अशंसाम अस्तु उत्तमं बहु उत्तमं। धन्यवाद तत्पश्चात् चकार इति अस्ति तर्हि कृ धातु अस्ति तत्र कृ धातोः लिट् लकार रुक्मिणीकरणे इति धातु लिट् लकार कः पठति अधुना अमित अमिता नमस्ते भगिनि नमस्ते कृ धातु किञ्चित् उच्चैः वदतु। कृ धातु डुक्रिन्नकरणे तनादिः उभयपदी सकर्मकः अनिट् भिदादिः कर्तरि लिट् लकारः चकार चक्रतुः चक्रुः चकर्थ चक्रथुः चक्र चक्र चकार चक्रुव चक्रुम। उत्तमं केवलं परस्मैपदी एव पठतु। धन्यवादाः। धन्यवादः। दर्शयामास इति रूपम् अस्ति तर्हि दृश्यधातु तत्र निजन्त अस्ति निजन्तकर्तरी दर्शयामास इति अस्ति तर्हि शङ्करनारायण दृशिम्र प्रेक्षणे ध्वादिः परस्मैपदी सकर्मकः अनिट् दर्शयान् चकार दर्शयामास दर्शयां बभूव दर्शयान् चक्रतुः दर्शयामासतुः दर्शयां बभूवतुः एकक्षणं किञ्चित् किञ्चित् तत्र कथं पठनीयम् इति वदामि। दर्शयान् चकार दर्शयान् चक्रतुः दर्शयान् चक्रुः तत्पश्चात् तत् सम्पूर्णं पठित्वा तत्पश्चात् दर्शयामास दर्शयामासतुः दर्शयामासुः तत्पश्चात् दर्शयां बभूव दर्शयां बभूवतुः दर्शयां बभूवुः इति पठनीयम्। तर्हि सम्यक् मनसि तिष्ठति। समीचीनं। दर्शयान् चकार दर्शयान् चक्रतुः दर्शयान् चक्रुः दर्शयामास दर्शयामासतुः अधुना मध्यमपुरुषे उत्तमपुरुषे अपि वदतु तत्पश्चात् मास इत्यस्ति। दर्शयान् चकर्थ दर्शयान् चक्रतुः दर्शयान् चक्र दर्शयान् चकर दर्शयान् चक्रुव दर्शयान् चक्रुम। उत्तमम्। दर्शयामास दर्शयामासतुः दर्शयामासुः दर्शयामासिथ दर्शयामासतुः दर्शयामास। दर्शयान् चकार मास इति अस्ति। दर्शयामास दर्शयामासिव दर्शयामासिम
उत्तमम्। अधुना दर्शयां बभूव दर्शयां बभूवतुः दर्शयां बभूवुः दर्शयां बभूविथ दर्शयां बभूवथुः दर्शयां बभूव दर्शयां बभूव दर्शयां बभूविव दर्शयां बभूविम। उत्तमं। केवलम् अत्र दर्शयाञ्चकार इति रूपद्वयम् अस्ति कृ धातु, कृ इत्यत्र केवलं तत्र एव रूपद्वयम्। अस्तु, उत्तमं। तर्हि अधुना क्षिप इति धातुः अस्ति, तत्र लिट् लकारः। क्षिप वेंकटरामन जी, चित्तूर वेंकटरामन जी। नमस्ते मैडम। क्षिपं नमस्ते। प्रेरणे द्विवादिः परस्मैपदी सकर्मकः अनिट् कर्तरी लिट् लकारः। शिक्षेप शिक्षिपतुः शिक्षिपुः शिक्षेपिथ शिक्षिपतुः शिक्षिप शिक्षेप शिक्षिपिव शिक्षिपिम। उत्तमम्। तर्हि किञ्चित् पश्यामः अस्माभिः। चकार इति दर्शनम्। कथयामास इति अस्ति, परन्तु बहुवारम् अस्माभिः दृष्टं। दर्शयामास इति अपि कृतम् अस्माभिः। तर्हि अस्तु, उत्तमं। तर्हि नूतनश्लोकात् प्रारम्भं कुर्मः। धन्यवादाः सर्वे। अस्तु, तर्हि नूतनश्लोकम् अस्ति उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्थि महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम्। पदविच्छेदं करोमि। उत्स्मयित्वा महाबाहुः प्रेक्ष्य च अस्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं। केवलम् एकत्र एव तत्र सन्धिः अस्ति, च योग अस्ति इति अस्ति। अधुना तत्र अन्वयं पश्यामः। उत्स्मयित्वा महाबाहुः प्रेक्ष्य च अस्ति महाबलः पादाङ्गुष्ठेन चिक्षेप। तर्हि चिक्षेप इति धातुः, तत्र चिक्षेप इति स्वीकृत्य कर्ता कः, कर्म कः इति सर्वं द्रष्टव्यम्। कः चिक्षेप? अत्र तु लिखितं नास्ति, परन्तु रामः इति अस्ति। रामः चिक्षेप। किं चिक्षेप? तर्हि तत्र किं चिक्षेप, केन चिक्षेप, कथं चिक्षेप इति सर्वम् अत्र पश्यामः। किं कृत्वा चिक्षेप इत्यस्य उत्तरम् अस्ति उत्स्मयित्वा। किं नाम उत्स्मयित्वा? अत्र आर्षरूपं वर्तते, तत्र ल्यप् भवेत्, परन्तु क्त्वा इति लिखितमस्ति, आर्षरूपम् अस्ति। तर्हि तत्र कथम् उत् योगस्मि इत्यस्य उत्स्मित्य उत्स्मीय इति लेबन्तरूपं करणीयम्। तर्हि रामः उत्स्मयित्वा चिक्षेप। तथा च किं कृत्वा चिक्षेप? प्रेक्ष्य चिक्षेप। किं प्रेक्ष्य चिक्षेप? अस्थि प्रेक्ष्य चिक्षेप। रामः कीदृशः? रामः महाबलः। रामः इति तु श्लोके साक्षात् न लिखितं, परन्तु महाबलः इति लिखितमस्ति। तर्हि अस्माकं कर्तृपदं विशेषणरूपेण अत्र महाबलः इति स्वीकर्तव्यम्। महाबलः उत्स्मयित्वा
अस्थि प्रेक्ष्य चिक्षेप। केन चिक्षेप? पादांगुष्ठेन चिक्षेप। तथा च महाबलः रामः इतोपि कीदृशः अस्ति? महाबाहुः रामः, महाबलः रामः। चिक्षेप, पादांगुष्ठेन चिक्षेप। किं चिक्षेप? तर्हि अस्थि चिक्षेप इति स्मर्तव्यम्। कस्य अस्ति इति स्मरणे अस्ति खलु? दुन्दुभि नामक राक्षसस्य अस्ति सन्ति, तत् चिक्षेप इति। तत्र कुत्र चिक्षेप? दशयोजनं चिक्षेप। कियत् दूरं चिक्षेप इति प्रश्ने सति दशयोजनं चिक्षेप। तथा च किं चिक्षेप? दशयोजनं सम्पूर्णं चिक्षेप। तत्सर्वम् अस्ति यद्वर्तते रामः दशयोजनं चिक्षेप। तर्हि अन्वयः कथं भवति? सम्पूर्णं महाबाहुः महाबलः रामः अस्थि प्रेक्ष्य उत्स्मयित्वा च पादांगुष्ठेन सम्पूर्णं दशयोजनं चिक्षेप इति अन्वयः भवति। व्याकरणं पश्यामः, तत्पश्चात् अर्थं, तत्पश्चात् समासविग्रहः। उत्स्मयित्वा, अत्र त्वान्त अव्ययं न भवेत् परन्तु ल्यबन्त अव्ययं भवेत्। यतोहि उत् इति उपसर्गः अस्ति। यदा उपसर्गः अस्ति तर्हि त्वासान्ये ल्यप् इति आदेशः भवति। तर्हि ल्यप् भवेत्, परन्तु आर्षरूपम् अस्ति इति कृत्वा तत्र यथा वर्तते तथैव स्वीकरणीयम्। उत्स्मयित्वा नाम किंचित हसित्वा, थोड़ा सा हंसकर। महाबाहुः, महाबाहुः जिनके बाहु लंबे हैं, लंबे बाहु वाले। महाबाहु उकारांत पुल्लिंगी प्रथमा एकवचनम। प्रेक्ष्य, प्र तथा च ईक्ष्य, यहाँ ल्यप है तो देख कर, ऐसा उसका अर्थ है। च अव्यय है और अर्थ है उसका। अस्थि, अस्थि नपुंसकलिंगी शब्द है और उसकी द्वितीया एकवचनम अस्थि इति अस्ति। महाबलः, महाबल अकारांत पुल्लिंगी प्रथमा एकवचनम, समासः अस्ति अत्र। पादांगुष्ठेन, पादांगुष्ठ पुल्लिंगी तृतीया एकवचनम पादांगुष्ठेन इति वर्तते। चिक्षेप, अधुना एव अस्माभिः पठितं क्षिपधातोः कर्तरि लिट् लकार प्रथमपुरुषे एकवचनं। सम्पूर्णं, सम्पूर्णं, सम्पूर्ण इति अकारान्त नपुंसकलिङ्गी पदम् अस्ति, तस्य द्वितीया एकवचनं। दशयोजनं, दशयोजन अकारान्त नपुंसकलिङ्गी द्वितीया एकवचनम् अस्ति। तर्हि अर्थः किं भवति सम्पूर्णस्य? महाबलशाली श्री राम ने दुंदुभि के अस्थि के समूह को देखा और हंसकर उसे अपने पैर के अंगूठे से 10 योजन दूर तक फेंक दिया। आपको अगर स्मरण में है तो पहले सुग्रीव जो है उसने राम को वाली के बल का वर्णन किया है और दुंदुभि का शरीर दिखाया है। इतने बड़े दुंदुभि को वाली ने मार दिया है। तो सुग्रीव जी को विश्वास नहीं था कि क्या राम वाली का वध कर सकेंगे, उनकी मदद कर सकेंगे। तो राम ने थोड़ा हंसकर उन्हें कृति से दिखा दिया कि वो क्या कर सकते। तो अभी हम जो समास है उसका विग्रह देखते हैं। तो पहला सामासिक पद है महाबाहुः।
महान्तौ बाहू यस्य सः बहुव्रीहि समासः अस्ति। महान्तौ द्विवचनस्य, बाहू यस्य सः बहुव्रीहि समासः। महाबलः, बल इति शब्द नपुंसकलिङ्गे अस्ति, तर्हि बलं, महत् बलं यस्य सः महाबलः, महत् बलं यस्य सः महाबलः। महाबलः इति रामस्य विशेषणमस्ति, रामस्य कृते प्रयुक्तमस्ति इति कृत्वा पुल्लिङ्गे भवेत्, अतः अन्तिमं रूपं समासस्य महाबलः इति पुल्लिङ्गे वर्तते। महत् बलं यस्य बहुव्रीहि समासः। पादाङ्गुष्ठेन, पादस्य अंगुष्ठः पादाङ्गुष्ठः, पादाङ्गुष्ठेन इति उपयुक्तम् इति कृत्वा तेन इति वक्तव्यम्। पादस्य अंगुष्ठः तेन पादाङ्गुष्ठेन। अत्र षष्ठी तत्पुरुषसमासः वर्तते। दशयोजनम्, अत्र कर्मधारय समासः अस्ति। दशयोजनं कर्मधारय समासः, दश तथा च योजनं कर्मधारय समासः अस्ति। तर्हि प्रश्नाः पृच्छामि, तत्पश्चात् व्युत्पत्तिं पश्यामि। Arsha Rupa is the root which we can't derive by Paninian Sanskrit. And Paninian Sanskrit was created in a later period, but the creations of Rishis were earlier. So by Rishi is Arsha. ऋषियों से बनाया हुआ, इसलिए उसे आर्ष कहते हैं। सी उस्मयित्वा इत्यत्र त्वान्तः अस्ति, परन्तु रूपपरिचये तत्र ल्यप् कृत्वा अस्माकं रूपपरिचयं लेखनीयम्। What I should clarify, Sushila ji, I did not understand. आर्षरूपम् इति अधुना एव मया स्पष्टीकृतं वर्तते। इतोपि प्रश्नः अस्ति चेत् पृच्छन्तु। अस्तु, अस्तु। उत्स्मयित्वा इत्यत्र उत्स्मित्य इति भवेत्। लप् अस्ति, कृदन्तम् अस्ति, उद् उपसर्गपूर्वक क्ष्मिङ् ईषद् हसने इति धातुतः लप् प्रत्ययं कृत्वा उत्स्मित्य इति रूपं भवति। अत्र त्वा न करणीयं, यतोहि तत्र आर्षरूपम् अस्ति, तस्य अस्माभिः व्युत्पत्ति न दीयते। अव्ययम् आर्षरूपम् इति अस्ति। उत्स्मित्य इति ल्यप् यद् वर्तते तत् आर्षरूपम् अस्ति। अग्रे बाहु इति अस्ति। बाहु नाम तत्र उणादि प्रत्ययः अस्ति। बाध्रुविलोडने इति धातुतः हु इति उणादि प्रत्ययः भवति। तत्पश्चात् बाहु शब्दः पुल्लिङ्गे वा स्त्रीलिङ्गे उत्पन्नं भवति। प्रेक्ष्य, प्रेक्ष्य इत्यत्र प्र उपसर्गपूर्वक ईक्ष्य दर्शने इति धातुतः ल्यप् प्रत्ययः भवति। प्रेक्ष्य इति रूपम् आगच्छति। ल्यप् इति कृदन्त प्रत्ययः वर्तते। अस्थि, अस्थि इत्यत्र असुक्षेपणे धातुतः थिन् इति उणादि प्रत्ययः आगच्छति। उणादि प्रत्ययः कृदन्त प्रत्ययः अस्ति, क्षम्यताम्, थिन् इति कृदन्त प्रत्ययः अस्ति, नपुंसकलिङ्गे भवति। बल इति अस्माभिः बहुवारं दृष्टं। बल योग अच्, बलम् अस्य अस्ति इति बल तद्धितान्तरूपं वर्तते। पादाङ्गुष्ठेन इत्यत्र पाद इति यद् वर्तते, पदगतौ इति धातुतः घै प्रत्ययं कृत्वा पाद इति शब्दम् आगच्छति। घै इति कृदन्त प्रत्ययः अस्ति। पद्यते अनेन इति पाद। गमनं, पद्यते नाम गम्यते अनेन इति अर्थ। अंगुष्ठः, अंगु उपसर्ग
अंगु इति पूर्वपदं ष्ठागति निवृत्तौ धातुतः क इति प्रत्ययः भवति। क इति कृदन्तप्रत्ययः अस्ति। पुल्लिङ्गे रूपं भवति। अंगौ पाणौ तिष्ठति इति अंगुष्ठ। हाथ के ऊपर जो रहता है वो संपूर्ण। सम उपसर्ग पूर्वक। Someone is on unmute or something? संपूर्ण सम उपसर्ग पूर्वक पूरी अप्यायने धातुतः निच् प्रत्ययं कृत्वा अग्रे त इति प्रत्ययः भवति। त इति प्रत्ययः कृदन्त प्रत्ययः वर्तते। अत्र विशेष्यनिघ्नः अस्ति त इति प्रत्ययः। तर्हि एतद् न क्षम्यताम्। दशन् दशयोजनम् इत्यत्र दशन् इति दशरथ इत्यत्र अपि अस्माभिः दृष्टं खलु। दशन् इति कथं व्युत्पद्यते इति चेत् दशि भाषायाम् इत्यत्र कनिन् इति उनादिप्रत्ययं कृत्वा दशन् इति आगच्छति। विशेष्यनिघ्नः वर्तते। योजन इत्यत्र युजिर् योगे धातुतः ल्युट् प्रत्ययं कृत्वा नपुंसकलिङ्गे योजनम् इति रूपम् आगच्छति। भावार्थक ल्युट् प्रत्ययः अस्ति। ल्युट् प्रत्ययः कृदन्त प्रत्ययः वर्तते। What about project now? Earlier project questions are visible, not visible now. Which project questions you are talking about? There is a PDF sent on WhatsApp. In that the details of project questions are there, and you might have received an email about when and how to upload the project. So we'll talk about it later. Okay. So in Shloka 65, Sampurna Dashayojana are in Dvitiya Vibhakti. Why are they not associated with the Karma Padam Asthi but are considered as Kriya Vishesh? Okay, that is the question. So Pashyatu. Atra kim asti? Mahabahuhu Mahabalah Ramah Asthi Preksha Utsmaitva च पादांगुष्ठेन कथं चिक्षेप कुत्र चिक्षेप कियत् दूरं चिक्षेप तर्हि कियत् दूरं चिक्षेप इत्यस्य उत्तररूपेण दशयोजनं दूरम् इति आगच्छति। सम्पूर्णं चिक्षेप तर्हि सम्पूर्णम् इति तत्र चिक्षेप इत्यस्य विशेषणं क्रियाविशेषणम् अस्ति। क्रियाविशेषणं सामान्यतः कर्म इव द्वितीयान्तरूपं भवति। कुत्रचित् तृतीयान्तं भवति, परन्तु मुख्यतः द्वितीया विभक्ति एव भवति। परन्तु कर्मपदं नास्ति। कथम् अवगन्तव्यम् इति चेत् अत्र अस्थि क्या फेंका है? अस्थि फेंका है। मतलब फेंकने की क्रिया जो है वो किसके ऊपर हो रही है? अभी आप समझिए, आपके हाथ में एक लकड़ी है और आप फेंक रहे हैं। तर्हि वाक्यं कथं भवति? सः दण्डः क्षिपति। तर्हि सः दण्डं क्षिपति इति अस्ति। तर्हि किं क्षिप्यते? तर्हि दण्डं क्षिप्यते, दण्डः क्षिप्यते। क्या फेंका जा रहा है? दंड को फेंका जा रहा है। मतलब फेंकने की क्रिया जो हो रही है
एज अ रिजल्ट किसके ऊपर हो रही है, तर्हि क्या फेंका जा रहा है, इसका उत्तर दंड है, तो वह कर्म हुआ। वैसे ही अस्थियों को फेंका जा रहा है, इसलिए अस्थि कर्म पद है, न कि संपूर्णम। संपूर्ण यहाँ पे क्रिया विशेष है, और दशयोजन जो पद है वह तो कितने दूर तक भेजा है, इसका उत्तर है। संपूर्ण इत्यत्र पूर्ण धातुकः अस्ति, अस्माभिः किं दृष्टं, तत्र पूरि अप्यायने इति धातु दशमगणीय धातु अस्ति, स्वार्थे निजन्तः भवति, निच् प्रत्ययः स्वार्थे आगच्छति। निच् प्रत्ययः दशमगणीयः अस्ति चेत् कुत्रचित् स्वार्थे भवति, कुत्रचित् प्रेरणार्थे। अत्र स्वार्थे अस्ति, अर्थपरिवर्तनं परिवर्तनं किमपि न भवति। अस्तु, अग्रिमं श्लोकं प्रति गच्छामः। I will take the questions later, whatever are remaining. बिभेद च पुनः सालान् सप्तैकेन महेषुणा गिरिं रसातलं चैव जनयन् प्रत्ययं तदा। तो आगे वो क्या कर रहे हैं राम, उनको प्रत्यय देने के लिए, विश्वास देने के लिए। बिभेद च पुनः सालान् सप्त एकेन महेषुणा, सप्तैकेन इत्यत्र संधि अस्ति, सप्त एकेन गिरिं रसातलं च एव जनयन् प्रत्ययं तदा। अस्तु, तर्हि अन्वयं कुर्मः। अत्र किं वर्तते, बिभेद इति क्रियापदं प्रथमे एव तत्र वर्तते। बिभेद च पुनः सालान् सप्त एकेन महेषुणा गिरिं रसातलं चैव जनयन् प्रत्ययं तदा। अस्तु, तर्हि बिभेद किं कुर्वन् बिभेद, जनयन् बिभेद, किं जनयन् बिभेद, प्रत्ययं जनयन् बिभेद, केन बिभेद, महेषुणा बिभेद, कीदृशेन महेषुणा, एकेन महेषुणा बिभेद। अत्र कः इत्यस्य उत्तरं श्लोके नास्ति, परन्तु अस्माभिः अवगम्यते रामः इति एव क्रियापदं, तत्र कर्तृपदम् अस्ति। तर्हि अग्रे किम् इतोपि किं बिभेद इति चेत् सालान् गिरिं रसातलं च बिभेद। कति सालान् बिभेद, सप्त सालान् बिभेद, गिरिं बिभेद, रसातलं बिभेद, पुनः इति अस्ति, च तथा च पुनः। तर्हि सम्पूर्णस्य अन्वयं कथं करणीयम् इति चेत् तदा रामः इति अस्माभिः स्वीकरणीयम्, अत्र साक्षात् लिखितं नास्ति, अध्याहारः करणीयः। तदा रामः प्रत्ययं जनयन् एकेन महेषुणा सप्त सालान् गिरिं रसातलं च पुनः बिभेद इति अन्वयं भवति। तर्हि अर्थं पश्यामः अधुना। बिभेद इत्यत्र भिद इति धातु अस्ति, तस्य कर्तरि लिट् लकार प्रथमपुरुषे एकवचनम् अस्ति, बिभेद इति, भेद दिया, भेदन किया। च और पुनः अव्यय है, च मतलब और पुनः मतलब फिर से एक बार। सालान, साल ये वृक्ष का नाम है, साल अकारांत पुल्लिंगी द्वितीया बहुवचनम। सप्त, सप्तन यह प्रातिपदिक है, और उसका यहाँ पर पुल्लिंगी रूप है, और द्वितीय बहुवचनम वर्तते। एकेन, एक यह संख्यावाचक पद है, उसकी तृतीया एकवचनम। महेषुना मतलब बड़े बाण से, महाईशुना, ईशु मतलब बाण, महेशु
इति प्रातिपदिकं पुल्लिङ्गे तत्र तृतीया एकवचनं महेशुना इति वर्तते। गिरिं गिरि इति इकारान्त पुल्लिङ्गे पदं वर्तते, तस्य द्वितीया एकवचनं गिरिम् इति वर्तते। रसातलं तत्र पातालानां नामानि सन्ति, तत्र एकमस्ति रसातलम् इति। रसातल अकारान्त नपुंसकलिङ्गे द्वितीया एकवचनं। चैव इत्यत्र चकार तथा च एव इति अव्ययद्वयम्। जनयन् यहाँ पर शत्रु प्रत्ययान्त है। जनयत् इति प्रातिपदिकं, तस्य पुल्लिङ्गे प्रथमा एकवचनं जनयन् इति अस्ति। जगाते हुए ऐसा उसका अर्थ है। प्रत्ययम प्रत्ययम मतलब कॉन्फिडेंस, विश्वास, ऐसा अर्थ है उसका। प्रत्यय अकारांत पुल्लिंगे द्वितीया एकवचनम, तदा मतलब उस समय। तर्हि संपूर्णस्य अर्थ अवगमनं करणीयम्। अपने बल के विषय में सुग्रीव को संदेह युक्त जानकर उसके संदेह को दूर करने के लिए अपने एक विशाल बाण से 7 साल वृक्षों को तथा वहां पर विद्यमान पर्वत तथा रसतल को विदीर्ण कर दिया, उसका भेदन कर दिया, ऐसा इस श्लोक का अर्थ है। समास देखते हैं। विभेद च पुनः सालान सप्त एकेन, यहाँ तक कुछ भी सामासिक पद नहीं है। महेशुना यहाँ पर सामासिक पद है। महान ईशुः या फिर महान च सह और असौ ईशुः महेशुः कर्मधारय समास है। और आगे महेशुना यहाँ तृतीया है, इसलिए तेन वी नीड टू ऐड। महान च सह ईशुः महेशुः तेन महेशुना कर्मधारय समास। अस्तु, एतावत्पर्यन्तम् अधुना अग्रे गन्तव्यम्। बिभेद च पुनः सालान्, साल इति वृक्षस्य नाम अस्ति। शलगतौ धातुतः घञ् इति कृदन्तप्रत्ययः भवति, पुल्लिङ्गे वर्तते। सल्यते इति सालः। सप्तन् इति संख्यावाचकं पदं, तत्र शप समवाये इति धातुतः कनिन् इति उणादिप्रत्ययः भवति, तेन विशेष्यनिघ्नः सप्तन् इति पदम् आगच्छति। एक इत्यत्र कन इति उणादि प्रत्ययान्त इणगतौ धातु से कन प्रत्यय हुआ है और यह विशेष्य निघ्न होता है। कन यह उणादि प्रत्यय। ईशु, ईशु मतलब बाण। ईश गति हिंसा दर्शनेशु, इस धातु से उ यह उणादि प्रत्यय हुआ है। पुल्लिंग या स्त्रीलिंग में इसके रूप बनते हैं। ईश, ईष्यते हिंसते अनेन इति ईशु। गिरि, गिरि गृह निगरणे धातु से की प्रत्यय बना हुआ है। यह की जो प्रत्यय है वो कृदंत प्रत्यय है। गिरति इति गिरि। रसा, रसा यह एक पाताल का नाम है, लेकिन ये शब्द कैसे बना है? तो रस इस धातु से, रस शब्द से अग्रे अच यह तद्धित प्रत्यय बनाकर आगे स्त्रीलिंग रूप चाहिए, इसलिए टाप प्रत्यय लगाया गया है। यह स्त्री प्रत्यय है। रसः अस्य अस्ति इति रसा, अस्याः अस्ति इति रसा। अस्तु, तल इत्यत्र तल प्रतिष्ठायाम इस धातु से अच यह कृदंत प्रत्यय लगाकर तल शब्द व्युत्पन्न होता है। यह पुल्लिंग या नपुंसकलिंग में बनता है। जो सप्त नरक है उनके नाम है अतलम, वितलम, सुतलम, तलातलम, महातलम, रसातलम और पातालम। ये सप्त नरकों के नाम है। ये प्रथम, द्वितीय, तृतीय क्रम पूर्वक। तो रसातलम यह षष्ठम नरक है और अंतिमम अस्ति पातालम। जनयत, जनि प्रादुर्भावे धातु से निच प्रत्यय लगाकर
फिर शत्रु प्रत्यय लगाया गया है और यह शत्रु कृदंत प्रत्यय है, विशेष्य निघ्न बनता है। प्रत्यय, यहाँ पर यह जो प्रत्यय शब्द है वह कैसे व्युत्पन्न होता है, तो प्रति उपसर्ग पूर्वक इणगत धातु से अच यह कृदंत प्रत्यय लगाकर प्रत्यय शब्द बन जाता है और यह प्रतीयते अनेन इति प्रत्ययः पुल्लिंगे भवति। अस्तु। Seven. I have already answered the question. How many talas are there? Okay. So next shloka, we will go to the next shloka. Tatah pritamanaha manaste na vishwastah sah mahakapihi kishkindam ramasahito jagamacha guham tada. Now we will do the padavicheda. Tatah pritamanaha te न विश्वस्तः सः महाकपिः किष्किन्धां रामसहितः जगाम च गुहां तदा। न इति कुत्र अस्ति, च इति भवेत्, न इति नास्ति, च इति भवेत्। ततः प्रीतमनाः ते च विश्वस्तः सः महाकपिः किष्किन्धा रामसहितः जगाम च गुहां तदा। ओ तेन इत्यत्र नकारः वा, किञ्चित् क्लेशकरः। अन्वयं पश्यामः। जगाम इति क्रियापदं वर्तते। ततः इति प्रथमम् अस्ति। ततः नाम पूर्वं किमपि अभवत्, तत्पश्चात् अग्रे अधुना किं भवति इति स्पष्टीक्रियते अस्मिन् श्लोके। ततः जगाम, कः जगाम इति चेत् महाकपिः जगाम। महाकपिः नाम सुग्रीवः। ततः महाकपिः जगाम। कीदृशः? सः महाकपिः जगाम। तथा च इतोपि कीदृशः? रामसहितः महाकपिः। तथा च कीदृशः? प्रीतमनाः महाकपिः, विश्वस्तः महाकपिः। केन प्रीतमनः, केन विश्वस्तः? तेन, नाम कीदृशं प्रदर्शनं रामेण क्रियते तेन महाकपिः विश्वस्तः प्रीतमनः जातः। तथा च रामसहितः सः जगाम। कुत्र जगाम? गुहां जगाम। कीदृशीं गुहां? किष्किन्धां गुहां जगाम। तर्हि सम्पूर्णस्य अन्वयं कथं भवति पश्यतु। सः ततः सः महाकपिः तेन प्रीतमनाः विश्वस्तः रामसहितः किष्किन्धां गुहां कदा जगाम। पश्यतु, ततः सः महाकपिः तेन प्रीतमनाः विश्वस्तः च तदा रामसहितः किष्किन्धां गुहां जगाम। ततः यह अव्यय है, मतलब उसके बाद। प्रीतमनाः, प्रीतमनस् इति प्रातिपदिकम् अत्र पुल्लिङ्गे प्रयुक्तं वर्तते। पुल्लिङ्गे एकवचनं प्रीतमनाः। तेन इत्यत्र तद् इति सर्वनाम, तस्य पुल्लिङ्गे तृतीया एकवचनं तेन इति रूपम्। विश्वस्त अकारान्त प्रातिपदिकं विश्वस्त इति, तस्य पुल्लिङ्गे प्रथमा एकवचनं। सः इत्यत्र तद् इति सर्वनाम, तस्य पुल्लिङ्गे प्रथमा एकवचनं सः इति रूपम्। महाकपिः, महाकपि इकारान्त पुल्लिङ्गरूपं प्रथमा एकवचनं महाकपिः। किष्किन्धां,
किष्किन्धा आकारान्त स्त्रीलिंगी प्रातिपदिकं तस्य द्वितीया एकवचनं किष्किन्धाम् इति वर्तते। रामसहितः रामसहित अकारान्त पुल्लिंगी प्रथमा एकवचन। जगाम इत्यत्र क्रियापदम् अस्ति गम कर्तरी लिट् लकार अत्र प्रथम पुरुषे एकवचन। गुहां गुहा आकारान्त स्त्रीलिंग प्रातिपदिकं तस्य द्वितीया एकवचनं गुहाम् इति वर्तते। तदा इति अव्ययम् अस्तु। तर्हि अर्थ देखते हैं इसका। तब राम के बल से प्रसन्न तथा विश्वस्त सुग्रीव राम के साथ अपनी राजधानी किष्किंधा गुफा पर गए। यहाँ पर किष्किंधा नामक गुफा नहीं है, बल्कि अनेक पर्वतों के बीच में एक नगरी है, उसका नाम गुफा ऐसा यहाँ गुहा ऐसा यहाँ कहा गया है। तर्हि किष्किंधा नगरी है सुग्रीव की। समास देखते हैं। ततः प्रीतमनाः मनस् इति पदं नपुंसकलिङ्गे अस्ति, परन्तु अत्र सुग्रीवः इत्यस्य विशेषणरूपेण आगच्छति इति कृत्वा चन्द्रमस् इति पुल्लिङ्गे रूपं कथं भवति? चन्द्रमाः इति खलु। तथैव अत्र मनाः इति भवति। प्रीतमनाः प्रीतं मनः यस्य सः प्रीतं मनः यस्य सः बहुव्रीहि समासः वर्तते। महाकपिः महान् च असौ कपिः कर्मधारय समास। राम सहितः रामेण सहितः तृतीया तत्पुरुष समास। राम सहितः रामेण सहितः तृतीया तत्पुरुष समास। ततः एतद् यत् अव्ययपदं वर्तते तत् कथम् आगच्छति इति चेत् ततस् इति प्रातिपदिकं तत्र तस् इति तसिल् इति प्रत्ययः। तर्हि तद् इति प्रातिपदिकं तस्मात् तसिल् इति तद्धितप्रत्ययः भवति। तत् ततस् इति आगच्छति। ततस् इति ततः इति एव सकारस्य विसर्गः भवति। ततः इति अव्ययम्। प्रीत प्रीं प्रीतौ या प्रिय तर्पणे इस धातु से त प्रत्यय होकर प्रीत शब्द बनता है। यह विशेष्य निघ्न है, कर्तरी त है। मनस मन ज्ञाने इस धातु से असुन यह उणादि प्रत्यय लगाकर मनस शब्द बनता है। नपुंसकलिंग में रूप आता है। मन्यते अनेन करणे करणार्थे असुन प्रत्ययः अस्ति। विश्वस्त इत्यत्र वि उपसर्ग पूर्वक श्वस प्राणने धातु से क्त प्रत्यय लगाकर विश्वस्त शब्द बनता है। यह कृदंत है, तो प्रत्यय कृदंत है और विशेष्य निघ्न है। कपि कपि उणादि प्रत्ययांत शब्द है। कपि चलने धातु से ई यह उणादि प्रत्यय लगाकर कपि शब्द बनता है। कंपते इति कपि पुल्लिंगे भवति। किष्किंधा किम किम दुधाय धारण पोषणयोः इस धातु के आगे क यह प्रत्यय लगाकर आगे स्त्रीवाचक टाप प्रत्यय लगाया जाता है। यह किम किम इति पूर्वपदं भवति। तर्हि किम किम दधाति इति किष्किंधा नाम किम न ददाति सर्वं ददाति इति अर्थ किष्किंधा इति शब्दस्य। राम इति अस्माभिः बहुवारं दृष्टं। रमन्ते योगिनः अस्मिन् इति रामः घय्यन्त शब्दः अस्ति। घञ् इति कृदन्तः। सहित सम उपसर्ग पूर्वक दुधाय धारण पोषणयोः धातु से त प्रत्यय लगाकर सहित रूप बनता है और यह त प्रत्यय कृदंत है। कर्तरी त अस्ति विशेष्य निघ्नः वर्तते। गुहा इत्यत्र गुहु संवरणे धातु से क प्रत्यय लगाकर
आगे स्त्रीवाचक टाप प्रत्यय लगाया जाता है। यह क जो है वह कृदंत प्रत्यय। ओके, देखिए उणादि प्रत्ययों को कृदंत में ही रखा गया है। तो जो उणादि प्रत्यय है वो भी एक प्रकार के कृदंत प्रत्यय ही होते हैं। और कनिन अगर यहाँ पर उनादि लिखा है तो उणादि ही है। अब किसके बारे में कह रहा है? कनिन कौन से इसमें देखा है हमने? लेट्स सी, जस्ट अ मिनट। कनिन, हाँ सप्तन उणादि प्रत्ययांत है, यहाँ पर स्पष्ट लिखा है तो उणादि प्रत्ययांत। देखिए कंपने मतलब सदैव चंचल रहना। कंपन करना मतलब सदैव चंचल होना। कपि जो होता है वानर, उसका मतलब वो स्थिर नहीं रहता है, कंपन होते रहता है, चंचल होते रहता है। इसलिए वहां देखिए ये हमें हमेशा याद रखना है कि पहले शब्द बनते हैं, भाषा पहले आती है और उसके ऊपर से ये सब प्रकृति प्रत्यय व्याकरण ये सब उसके बाद आता है। तो कपि यह शब्द प्रचलित था। अभी उसको अगर प्रकृति और प्रत्यय इस साँचे में रखना है, इस ढांचे में डालना है, तो हमें किसी प्रत्यय की कल्पना करनी पड़ती है। और ये सब कल्पना किसने की है? तो पाणिनि मुनि ने की है, और जिन्होंने भी उणादि प्रत्यय की लिस्ट बनाई है उन्होंने की। तो उणादि प्रत्यय प्रायः ऐसा हो सकता है कि पाणिनि के पूर्व शाकटायन मुनि ने बनाए हैं, तो उनके प्रत्यय बनाए हुए थे। उनका स्वीकार करके पाणिनि मुनि ने सिर्फ कहा है कि उणादि प्रत्यय भी यहाँ पर आ सकते। तो यहाँ जो कपि शब्द बना है, तो और किसी प्रत्यय से वो व्युत्पन्न होना पॉसिबल नहीं है। तो अभी उणादि प्रत्ययों में ई यह एक प्रत्यय है और उसका अर्थ होता है कपि धातु का कंपते। कंपते मतलब टू ट्रैम्बल, टू मूव faster or to jump here and there. They are not very stable minded, so they are called as kapi. So all this we need to derive at a meaning. Can you please explain it in English? What kampate? Okay, I have already explained, but still I will try to explain. See, kampa means to tremble, to move again and again, not to be stable. So the monkeys are never stable, and therefore it is derived from kampa dhatu. Unadi pratyaya is a type of krudanta pratyaya. It is included in krudanta list, but unadi pratyayas were available for Panini, which are created by Shakatayana and few other munis. So unadi pratyayas are taken ready-made by Panini, and he just says that the unadi pratyayas are also krudanta. Okay, so I think I have explained your question and repeated it in English as well. So ekakshana kinchit. Yes, we have completed this part.
अमिता भार्गव, जिसको प्रश्न है वो ये हाथ ऊपर करे प्लीज। महोदय, आपने हाँ। मेरा सवाल का जवाब दे दिया है, शुक्रिया। ओके ओके, थैंक यू। चित्तूर वेंकटरमन जी। आपको प्रश्न है? शायद उन्होंने पहले ही हाथ ऊपर उठाया होगा। अस्तु। यस विद्या भगिनी। नमस्ते भगिनी। हम्म, अत्र स्प्रेड्शीट् मध्ये यत्र वयं कृदन्ताः तदिताताः तत् सर्वं सङ्गृहीकुर्मः, तत्र अन्ये कृत् प्रत्ययाः इति एकं ट्याब् अस्ति, तत्रैव उणादिप्रत्ययान्तमपि स्थापयामः वा? No, किम अस्ति? I think I have explained in the very first class that we are not discussing in detail about unadi pratyayas, as for unadi pratyaya there are different samhitas are available, different texts are available, and there are difference of opinions about it. So for sure we can't say that okay, this is the unadi pratyaya and this is not the unadi. Therefore, we are not including unadi. धन्यवादः। No one will ask you about unadi pratyayas in any of the exams, if in this course. धन्यवादः। So hopefully I have answered everyone's questions. Let me check what are the verbs we are seeing today. Chikshepa we already did. Vibheda iti kurmah. Bhid dhatu asti. वह पठति। No one is ready to read. Indu Kumar. Yes, Indu Kumar ji. हरि ओम भगिनी। भिद् विधिर् विधारणे रुधादिः उभयपदी सकर्मकः अनिट् कर्तरी लिट्लकारः परस्मैपदम् विभेद विभिदतुः विभिदुः विभेदिथ विभिदथुः विभिद विभेद विभिदिव विभिदिम। पुनः एकवारं वदतु। कर्तरी लिट्लकारः परस्मैपदं विभेद विभिदतुः विभिदुः विभेदिथ विभिदथुः विभिद विभेद विभिदिव विभिदिम। उत्तमम्। तर्हि अधुना यत् श्लोकमस्ति तत्र गम इति धातुः अस्ति, जगाम इति रूपम् अस्माभिः बहुवारं दृष्टं, तर्हि तत्र क्लेशः एव नास्ति। कल्पगाजी। गम धातु श्रूयते वा भगिनि? आमामां श्रूयते, वदतु। गम धातु गम गतौ बादिगणः परस्मैपदी सकर्मकः अनिट् कर्तरि लिट् लकारः परस्मैपदम् जगाम जग्मतुः जग्मुः जगन्थ जग्मथुः
जग्म जगमिथ इति अपि अस्ति खलु? जगन्थ जग्मिथ जग्मथुः जग्म जग्म जगम जगाम जग्मिव जग्मिम। अस्तु, अत्र जगन्थ जगमिथ इति अस्ति। उत्तमं। तर्हि प्रायः अस्माभिः सर्वं सम्पूर्णं कृतम्। So till 67 we have completed. I hope I have answered all the questions. Let me check one. Now about the project. Anonymous attendee, please write your name. How do I understand who is asking the question? This is the first time I'm asking a question, Bhagini. I don't know what to write. Anonymous or something. It said send. I just sent it. Prakriti Vishay. Prakriti Vishay. Your good name. Your good name. Kalpagarani. Kalpagarani. Oh, okay. So you only anonymous attendee, and now I can. I didn't know how to type it, Bhagini. This is the first time. Okay. Astu. Chinta masti. Tarhi Prakruti nama kim iti it is your question, right? Am Bhagini. So I have answered in the last time also, but again I will explain it. See, this prita yogakta iti udaharanam yadi svikriyate, tarhi tatra pring pritau iti pratipadikam vadhatu yad vartate, tat prakrutihi vartate, ta iti pratyayah asti. अत्र मनज्ञाने इति प्रकृतिः असुनिति प्रत्ययः, कपि चलने इति प्रकृतिः इ इति प्रत्ययः, तद् इति प्रकृतिः तसिल् इति प्रत्ययः। अवगतं खलु? अवगतं भगिनि, अवगतं। प्रातिपदिकं प्रकृति समानमेव वा? न, तत्र प्रकृति in Sanskrit there are two types of prakriti. One is either pratipadik or it can be a dhatu. Verb, okay? Root verb. Those can be prakriti. And we add pratyaya to that. Now for the project list of adjectives, do they need to be samasa padani only or they can be taddhitantani? Whatever adjectives you want to discuss from 1 to 50 shlokas, that you can take. It can be taddhita or samasa. You have to explain it with the details I have mentioned already. And those are in that document. इंदु कुमार जी, आपको कोई प्रश्न नहीं है तो आप हाथ नीचे ले सकते हैं। अमिता भार्गवा जी, आप हाथ नीचे ले सकते हैं। सो आई विल अंडरस्टैंड हु इज हैविंग क्वेश्चन। यस मुरली जी। You are not, I can't hear you over there. You are not audible. Please send the questions in writing. Okay. Astu. Brinda Bhagini. What is the question? उदाहरण कपि इति शब्दे कृति कपि अनन्तरं प्रत्यय एतादृशं लेखितुं शक्नुमः वा? पुनः एकवारं पृच्छतु। कपिः इत्यत्र इति कपि उदाहरणं कपि शब्दे प्रत्ययः कपि अनन्तरं प्रकृति कपि अनन्तरं प्रत्यय लेखितुं शक्नुमः वा? सत्यं तदेव लेखनीयम्। धन्यवादः।
Yes, Murli ji, you please write the question. You are not audible. Astu. So I think I have answered each and every questions raised by you, and we have completed 3 shlokas as usual. Tarhi prarthanam kurmah. Sarve bhavantu sukhinaः. सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादाः।